प्रतिभा प्रभा प्रमुख सद्गुणैर्निजैः अतिविस्मयं नियमिनां मनोनयन् पुरुधीः कदाचिदथ वेदनायकं विजनेशनैरुपससादतं वने सुविशेषशेषवदशेषवर्णित प्रतिबोद्धुरस्य ननु शिष्यतोचिता गुरुमानसस्य गुरुतापि सत्पतेः इति सोपसत्तिरमरैरमान्यत पुर एव पूरितमपूरयत् पुनः ननु कृष्ण एष परमार्थसङ्ख्यया भगवन्मनः पुरमिवायतं पुरा निजधाम तां च जगृहे तदद्भुतम् इतिहास सुंदर पुराण सूत्र सत् प्रिय पंचरात्र निज भाव संयुतम् अशृणोदनन्त हृदनन्दतो चिरात् परमार्थमप्यगणितागमावलेः ऋजुपुङ्गवस्य परिजानत स्वयं सकलं तदप्यलमनन्त जन्मसु स्वकृतोर्वनुग्रह बलादमुष्यतां विशिशेष शेष शयनः पुनर्धियम् अथ बादरायण सहाय संपदा प्रययौ प्रणन्तु ममितान्तरो युतः अपि नादिरायण पदोदितं हरेः वपुरन्तरं लसितमाश्रमान्तरे तमपश्यदाश्रमवरे प्रभूतधीः ज्वलनं ज्वलन्तमिव धूमवर्जितं वरवल्कलाकलितमौञ्जिमेखलं विलसज्जटावलयमादिपूरुषम् अतिदुर्जयेन्द्रियजयादिरूपिणा तपसा वसन्तमिव सन्ततं वने निजरूपभूत निरपेक्ष निर्मल प्रचुरात्मसौख्यरतमप्यनारतम् नयनद्वयेन नलिनप्रभामुषा परिफुल्लता विलसितेन विस्मयात् तमवेक्ष्य धर्मजमधर्मदुर्लभं मनसेति भूरितरमानसोऽस्मरत् जगतां चतुर्दशतयं चतुर्मुख प्रमुखैर्युतं प्रलयमानिनाययः सममुल्लसन् कमलयैव केवलं परमः स एष हि पुराणपूरुषः त्रिगुणाकृति प्रकृतितो महत्ततः त्रिविधामहं कृतिममर्त्य खान्यतः अपि भूत पंचकमितोण्डमण्डलं भगवानसाविह जगन्ति चास्त्रुजत् विधिवायुवीन्द्र शिव कौशिकेशकान् अमरामरानुगणरासुरादिकान् सृजति प्रपालयति हन्ति सन्ततं स्वगतिं प्रयापयति चैष लीलया अगणेय सद्गुणगणो विदूषणः स्ववशाखिलोऽप्यनुपचारत स्वयं स्मृतिकीर्तन प्रणतिभिर्विमुक्तये स्वजनस्य यात्ययमनेकरूपताम् चतुराननाय चतुरः पुरागमान् प्रददावसावनिमिषेश्वरः प्रभुः विनिहत्य हि श्रुतिमुषं पुरातनम् वपुषोद्धतं भयमुखेन सद्रिपुम् अमरेन्द्र वैरिभुजदण्डमण्डल प्रतिकर्ष पुष्कर पतद्धरोद्धृतिः विदधे वराह वपुषा मुनोर्मिमत् श्रुतिसिन्धुकच्छपतयाप्तरक्षिणा नरसिंह एष विददार दारुणं प्रतिघोदयेन खरचक्रतेजसा स्वरिपुं क्षणेन सरसस्फुरत्तनुं पृथुसत्त्वमिष्टजनभीतिभञ्जनः अपि वा मनोललितबाल्यवानयं प्रतिभाबलेन कृतदैत्यकौतुकः उपधेरदः कृतबलीन्द्रशात्रवः
स्वजनाय केवलमदात्परं पदम् कथयन्त्यमुं परशुभासमानगो हतमर्त्यदेव तमसं मुहुर्मुहुः जगतां हितं हरिमिवापरं हरिं गुरुशक्तितापसवरान्वयोद्भवम् करुणाकरः स वसुदेवमोददो भगवान् पुराहि मकरान्वये भवत् जितवान् दिशो दशरथोऽग्र्यसम्पदो जनको बभूव भुवि यस्य वैरिः भुजगेश्वरोऽपि भुवनेश्वर प्रियः समजन्यथारिदरजन्म भूव्यभूत् तममुष्य कान्तिविजितेन्दुमग्रजम् रमणीयमाहुरिह रामनामकम् जनकेन सोऽथ विरहासहिष्णुना मुहुरीक्षितो वनमनीयत प्रभुः चकितेन दुष्टजनतस्तपस्विना तत आसुरीं निशिचरीं जघानसः मुनिसप्ततन्तुकृतवैरबन्धनं कटुकेश्यरिष्टपदमुख्यदुर्जनं क्षपयन्तमुद्यतसुबाहुमाहवे तमथाभ्यनन्ददमरादिसद्गणः सवने विकस्वरगुणस्वरद्विजे स्फुरिते चरन् सकलगोकुलप्रियः इतकामतापसरसार्द्रधीगिरः प्रतिलालयन्न रमतैष सुन्दरीः सहजान्वितः सकलमित्रसंयुतो मधुरां पुरीं जनकवल्लभां गतः प्रविशन्निमां स जगदेकसुन्दरो नरनार्युदारनयनोत्सवोऽभवत् अथ खण्डितेश्वर धनुः सलीलया क्षपितोऽग्रसेन नृपपुत्र पौरुषः समुपास्य विप्रगुरुमब्जभूगुरुः स्वजनानमोदयदमेय तेजसा कमलामयं कमलपत्रलोचनां भुवमागतां नृपसुतां गृहीतवान् निजलीलया विजितराजशात्रवो मुदमापदाप्य पुरमब्धिदुर्गमम् स जगाम मातृजनतुष्टये किल त्वरितो वनं विदधदीप्सितं सताम् सह भार्ययापि शुभया महाजय ध्वजलक्ष्मणाग्र्य सुहृदा विना मुदा समतीतपर्वतपुरोगदुर्गमः खरदूषणादिसुजनद्विषो बहून् सनिहत्य विश्वभयदं सुदुस्सहं नरकं महातम उपानयत्क्रमात् रुचिराश्रमाचिरचिताग्र्यतेजसा प्रियया प्रियो भुवनमान्यया समम् भृशमाकुलीकृतमदप्रमादवत् सुरपारिजातहृदवापधामसः हरितामधीश नरदेवमण्डलं दशकं विजित्य परभीषणं मुहुः स्फुरितामिह प्रियतमां निजश्रियं भगवानुपैक्षत हरन्तमप्रियम् अभिवन्दितः पवननन्दनादिभिः स कदाचिदिन्द्रसुतवर्धको गवा निजराज्यमात्मदयिताय दत्तवान् हरिसूनवे हत विपक्षमुत्तमम् मुदमाप्य तत्र दयितोरुवार्तया मधुहा मरुत्सुतमुखप्रवृत्तया हरितिग्मचक्रलसितोऽब्धिमध्यगम् प्रययौ स पुण्यजनसेवितं पुरम् पृथुकुम्भकर्णगजराजमुद्धतं ससहोदरं स विबुधेन्द्रशात्रवम् धरणीभरं पृथुलचक्रमक्षिणोत् निशितेषु चक्रकृतविक्रमः प्रभुः अथ भार्यया हुतवहं प्रविष्टया सहितः सहोदरपुरःसरैरपि अयमाप्यधाम चिरमिष्टदः सतां निजमूलरूप परमैक्यमेवान् महिदास पूज्य चरणो द्विजादभूत्
विदितात् स विष्णु यशसो मलात्मनः इह यो दधे जगति पापशान्तये बहुधा महेति मतिदीप्तगोस्थितिम् सुतपोरुचेरयमपापकर्दमात् ननु मानवीतनयतामुपेयिवान् समयेन भूरि निजभक्तिपूरितान् समजीजनत्सु मनसः स देवराट् सुबृहत्पयोधरमिथः प्रसंहति प्रकटीभवत् परमयौवनाकृतिः असुराहिताम्बरविलासिनी तनुः प्रददावमुष्य सुरराशये सुधाम् सुजनाय दत्तपद आत्मशुद्धिदः सुकुमाररूप्य भवदेश शाश्वतः अनसूयया शुचिमनीषया धृतः परमादरेण मुनिपुङ्गवोढया दयितः सतां वृषभ एष भूधरो वपुरुद्वहन् परमहंसलक्षणम् व्यहरद्वलक्षतमपक्षशोभनम् परतत्त्वलिप्सु सनकादिवन्दितः उदपादिधर्मतनयो ह्ययं हरिः नरदेव सोदरमुदारविक्रमः अपि कृष्ण इत्यभिहितो मुदे सतां स्वयमेव यस्य सहजो व्यजायत परमात्मने सततमेकरूपिणे दशरूपिणे शतसहस्ररूपिणे अविकारिणे स्फुटमनन्तरूपिणे सुखचित् समस्ततनवे नमो नमः इति चिन्तयन्न विरलान्तरो हरिं प्रणनाम सप्रणयमाधृतो मुना अजितौ परस्पर सभाजितौ सतौ निकषा निषीदति पुरोपवेशिनौ विविधा विधाय किल तत्र संकथाः वदनं मुनीन्द्रतनयस्य सुन्दरम् अवलोक्य लोकपतिरानतं महा सुखतीर्थमाहरहसि स्म गामिमाम् शृणुदेव कार्यमवधार्य धैर्यवान् मधुदीर्यमाणमिदमार्य सम्मतम् भवितान्यदुष्करतरं विधाय यत् तरुणं तवावतरणं महाफलम् अपिधाय सूत्रहृदयं सतां प्रियं प्रविधाय भाष्यमधुना निजेच्छया अपरैः श्रुतिस्मृतिनिजार्थदूषकैः सुतरां तिरो भवति संविदाहता अपनेतुमेनमनयं कृतं खलैः प्रतिनेतुमात्मजनतां शुभां गतिं कुरु सूत्रभाष्यमविलम्बितं वृजेः सुमतेन योजय कवे श्रुतिस्मृतिः अमितामितामपि गिरं जगद्गुरोः इति तां निशम्य विरलेतरान्तरः वदतां वरस्तमवदत्तदातयोः विरहाक्षमः खलु चराचरेशयोः भवतो ऋतः सततसेवनामृते मम मन्तुमस्तु भगवन्ननुग्रहः न लभेय वल्लभतमेदृशं सुखं जगतां त्रयेऽपि जगदेकमङ्गलम् कलिकालकालितगुणे धरातले सुजनो नूनमधुनास्ति योग्यधीः परतत्त्ववर्णनमयोग्यतावते ननु हव्यदानमिव निन्द्यते शुने इति तं ब्रुवाणमयमब्रवीद्विभुः भुवि सन्ति सौम्य पुरुषा गुणोचिताः विमलान्मणीनिव गुणोज्झितानिमान् दयया विशोधय विशुद्ध गोगणैः तव कीर्तिरात्तिमतिमात्रमानयेत् अशुभान् प्रभाकर विभेव कौशिकान् कमलाकरानिव शुभान् प्रबोधयेत् परमाज्ञया मम विशेषतो निशम् इति सा महीधर मुखाद्विनिसृता जगतां सुखाय विशदा सरस्वती द्विजराज गो विषयतातिपूरितं प्रविवेश मध्व पृथु बुद्धिवारिधिम्
मतमित्यवेत्य महितं महतोः अभिधाय बाढमिति धीरमतिः अनयोर्नियोगमधिरोपितवान् स्वशिरस्य नन्यसुमहं प्रणमन् आम्नायास्त्रय इव तत्त्वबोधकास्ते पापघ्नास्त्रय इव पावकाः प्रजानाम् लोका वा सकलभृतस्त्रयोऽत्र रेजुः सानन्दा मुनिसुतधर्मसूनुमध्वाः इति श्रीमत्कविकुलतिलक त्रिविक्रम पंडिताचार्य सुत श्रीनारायण पंडिताचार्य विरचिते श्रीसुमध्व विजये महाकाव्ये आनन्दाङ्के अष्टमः सर्गः।